अथ वरत्नमाला स्तोत्रम् ततो रावणनीताया सीताया शत्रुकर्शनः इयेषपथमन्वेष्टुञ्चारणाचरिते पथि यस्य द्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति अनिर्वेदश्रियो मूलमनिर्वेदः सोकं अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्र नमोस्तु चन्द्रार्कमरुद्गणेभ्यः

हनुमान् निहन्ता मारुतात्मजः यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितन्तपः यदि चास्त्येकपत्नी त्वं शीतो भव हनुमतः